लिब्रियोफिस राइटर अक्षरटङ्कनं मूलप्रारूपं च इत्यस्मिन् मौखिकपाठे स्वागतम्। पाठेऽस्मिन् अधस्तनांशान् पठेम। राइटर मध्ये अक्षरसंरेखनं, चिह्नाङ्कनं, क्रमाङ्कनं च, राइटर मध्ये कट, कॉपी, पेस्ट आदि पर्यायाः, बोल्ड, अंडरलाइन, इटालिक्स पर्यायाः, राइटर मध्ये फॉन्ट नाम, फॉन्ट आकारः, फॉन्ट वर्णः च। अनेन वैशिष्ट्यप्रदानेन सामान्य अक्षराणाम् अपेक्षया कोऽपि प्रलेखः बहुवाकर्षकः, पठनसुलभः च भवति। वयमत्र ऑपरेटिंग सिस्टमत्वेन उबुन्तु लिनक्स 10.4, लिब्रियोफिस सम्पुटसंस्करणं 334 च उपयुञ्ज्महे। प्रथमं तावत् राइटर मध्ये अक्षरसंरेखनविषये पठेम। भवान् यदृच्छया नूतन प्रलेखम् उद्घाटयितुम् इमानि वैशिष्ट्यानि तत्र अन्वेतुं च शक्नोति। गतपाठे resume.odt नाम्ना पूर्वमेव अस्माभिः सञ्चिका निर्मिता अस्ति। वयं ताम् उद्घाटयेम। पूर्वम् अस्मत्सविधे resume इति टङ्कितशब्दः पत्रस्य मध्यभागे संरेखितः आसीत्। अथ तत् शब्दं चिनुमः, अलाइन लेफ्ट नुदामः च। भवान् पश्यति यत् शब्दः वामं गतः, नाम सः पत्रस्य वामभागे संरेखितः इति। यदि वयं अलाइन राइट नुदामः तर्हि भवान् द्रक्ष्यति यत् resume शब्दः अधुना पत्रस्य दक्षिणभागे आगतः। यदि वयं जस्टिफाई नुदामः तर्हि भवान् द्रक्ष्यति यत् resume शब्दः अधुना पत्रस्य वामदक्षिणभागाभ्यां समानरूपेण मध्ये आगतः। यदा भवान् पङ्क्तिं परिच्छेदं वा करोति तदा अस्य वैशिष्ट्यस्य वारंवारता स्यात्। इदम् अपाकुर्मः। यदा स्वतन्त्रबिन्दवः लेखनीयाः भवन्ति तदा चिह्नाङ्कनं, क्रमाङ्कनं च उपयुज्यते। प्रत्येकं बिन्दुः चिह्नाङ्कनेन, क्रमाङ्कनेन च आरभते। अनेन मार्गेण लेखस्थ विविधबिन्दुषु भेदः कर्तुं शक्यः। मेनु बार मध्ये फॉर्मेट् पर्यायं नुदित्वा ततश्च बुलेट्स् एण्ड नंबरिंग नुदित्वा इदं कर्तुं शक्यम्। बुलेट्स् एण्ड नंबरिंग पर्याये नुदित्वा भवान् यत् संवादपिटकं पश्यति तत् विविध टैब्स् मध्ये विविधशैलीः प्रददाति, याः भवान् प्रलेखे अन्वेतुं शक्नोति। नंबरिंग पर्यायं चित्वा क्रमाङ्कनं समानमार्गेण क्रियते। प्रत्येकं पङ्क्तिः नूतनक्रमाङ्केन च आरभते। अथ नंबरिंग टाइप शैल्यां सेकेंड स्टाइल नुदामः। अधुना ओके पिञ्जं नुदतु। अधुना भवान् स्वस्य प्रथमं विधानं कर्तुं सिद्धः। वयं name: रमेश टङ्कयामः। अधुना विधानं टङ्कयित्वा एंटर कीलं नुदतु। भवान् द्रक्ष्यति यत् नूतनचिह्नाङ्कनं, नूतनक्रमाङ्कः वा निर्मितः भवेत्। तत्र चिह्नेषु चिह्नं, क्रमाङ्केषु क्रमाङ्कः च भवितुम् अर्हति यत् भवतः प्रारूपप्रकारचयनम् अवलम्बते। अथ वयं resume मध्ये द्वितीयविधानं फादर्स नेम: महेश इति टङ्कयामः। पुनश्च एंटर कीलं नुदतु। मदर्स नेम: श्वेता च टङ्कयतु। तथैव वयं फादर्स ऑक्युपेशन: गवर्नमेंट सर्वेंट, मदर्स ऑक्युपेशन: हाउसवाइफ च इति भिन्नबिन्दुद्वयं टङ्कयेम। भवान् चिह्नानां कृते यथाक्रमं समासं वर्धयितुं, न्यूनीकर्तुं च टैब, shift, टैब कीज च उपयोक्तुं शक्नोति। बुलेट्स् एण्ड नंबरिंग पर्यायं पिधातुं प्रथमं हाउसवाइफ शब्दस्य निकटे बाणं स्थापयतु। प्रथमं एंटर कीलं च नुदतु। ततश्च बुलेट्स् एण्ड नंबरिंग संवादपिटके नंबरिंग ऑफ नुदतु। भवान् पश्यति यत् नूतनटङ्कित अक्षरार्थं चिह्नाङ्कनशैली उपलभ्यते। लक्षयतु यत् अस्मत् प्रलेखे अस्माभिः नेम शब्दः द्विवारं टङ्कितः। पुनः पुनः समानस्य अक्षरस्य टङ्कनस्य अपेक्षया वयं कॉपी, पेस्ट इति पर्यायौ उपयोक्तुं शक्नुमः। इदं कथं कार्यम् इति पठामः। अधुना वयं मदर्स नेम अक्षरेभ्यः नेम शब्दं डिलीट कुर्मः। कॉपी, पेस्ट च पर्यायौ प्रयुज्य नेम शब्दं पुनर्लिखेम। फादर्स नेम अक्षरेषु नेम शब्देन सह बाणं कर्षित्वा नेम शब्दं प्रथमं चिनोतु। अधुना मूषकस्य दक्षिणं नुदित्वा कॉपी पर्यायं नुदतु। मदर्स शब्दात् अनन्तरं बाणं स्थापयतु। पुनः मूषकस्य दक्षिणं नुदतु, पेस्ट पर्यायं नुदतु च। वयं पश्यामः यत् नेम शब्दः स्वतः लिप्तः। कॉपी निमित्तं Ctrl+C,
पेस्ट निमित्तं Ctrl V च पर्यायौ उपयुज्य इदं संक्षेपतः कर्तुं शक्यम्। बृहदाकारकं समानं प्रलेखं निर्मातुं विकल्पः असौ बहु उपयुक्तः, येन पुनरेकवारं सम्पूर्णलेखनस्य आवश्यकता नास्ति। लेख्यम् एकस्मात् स्थानात् अन्यत्र नेतुं कट पेस्ट चेति विकल्पौ अपि भवान् उपयोक्तुं शक्नोति। अधुना पठामः तत् कथं कार्यम्। प्रथमं मदर्स शब्दात् अनन्तरं नेम शब्दं डिलीट कुर्मः। एनं शब्दं कर्तयितुं लेपयितुं च प्रथमं फादर्स नेम विधानस्थं नेम शब्दं चिनोतु। मूषकस्य दक्षिणं नुदित्वा कट पर्यायं नुदतु। लक्षयतु यत् नेम शब्दः फादर्स शब्दस्य निकटे नैव दृश्यते, यः कर्तितः अथवा उच्छिन्नः। अधुना मदर्स शब्दात् अनन्तरं बाणं स्थापयतु। मूषकस्य दक्षिणं नुदतु च पेस्ट पर्यायं नुदतु। भवान् पश्यति यत् शब्दः अधुना मदर्स शब्दस्य पार्श्वे लिप्तः। कर्तयितुं Ctrl X इति शॉर्ट कीलः अस्ति। अतः कॉपिंग कटिंग मध्ये च भेदः नाम कॉपी पर्यायः मूलशब्दं तस्य स्थाने तथैव स्थापयति यतः सः अनुकृतः, अपि च कट पर्यायः तं मूलस्थानात् पूर्णतः निष्कासयति। फादर्स इत्यस्मात् नेम शब्दं लेपयामः, ततश्च अनुकुर्मः एजुकेशन डिटेल्स इति नूतनं शीर्षकं टङ्कयामः। राइटर मध्ये बुलेट्स नंबरिंग च पठनात् अनन्तरं वयं कस्यापि लेखस्य फॉन्ट नाम फॉन्ट आकारः च कथं परिवर्तनीयः अन्वेतव्यः वा इति पठिष्यामः। अधुना अस्मत्सविधे उपरितन फॉर्मेट टूलबार मध्ये फॉन्ट नेम नाम्नः क्षेत्रमस्ति। सामान्यतः फॉन्ट नाम लिबरेशन सेरिफ इति उत्सर्गेण न्यस्तं भवति। लेख्ये यदृच्छया फॉन्ट प्रकारं चेतुं परिवर्तयितुं च फॉन्ट नाम उपयुज्यते। यथा वयं एजुकेशन डिटेल्स इति शीर्षकस्य भिन्न फॉन्ट शैलीं भिन्न आकारं च कुर्मः। प्रथमं एजुकेशन डिटेल्स अक्षराणि चिनोतु। ततः फॉन्ट नेम क्षेत्रे अधस्तनबाणं नुदतु। भवान् ड्रॉप डाउन मेनु मध्ये फॉन्ट नेम पर्यायस्य विस्तृत विविधतां पश्यति। लिबरेशन सान्स शोधयतु, तत्र केवलं नुदतु च। भवान् पश्यति चितस्य अक्षरस्य फॉन्ट परिवर्तते इति। फॉन्ट नेम क्षेत्रस्य पार्श्वे अस्मत्सविधे फॉन्ट साइज क्षेत्रम् अस्ति। यथा नाम सूचयति, चितस्य लेख्यस्य आकारं वर्धयितुं न्यूनीकर्तुं वा फॉन्ट साइज उपयुज्यते, अथवा भवान् यत् टङ्कयितुम् इच्छति तस्य आकारं तत् विन्यासयति। प्रथमं वयं एजुकेशन डिटेल्स इति चिनुमः। साम्प्रतं फॉन्ट आकारः 12 इति दृश्यते। अधुना फॉन्ट साइज क्षेत्रे अधस्तनबाणं नुदतु, ततश्च 11 इत्यत्र नुदतु। भवान् पश्यति यत् अक्षरस्य आकारः न्यूनीभवति। समानरीत्या फॉन्ट आकारः वर्धयितुं शक्येत। फॉन्ट आकार विषयकं पठित्वा वयं राइटर मध्ये फॉन्ट वर्णः कथं परिवर्तनीयः इति पठेम। अस्मिन् प्रलेखः अथवा कतिचन पङ्क्तयः लिखिताः तस्य लेख्यस्य वर्णं चेतुं फॉन्ट कलर उपयुज्यते। यथा वयं एजुकेशन डिटेल्स इति शीर्षकं वर्णयामः। अतः पुनः एजुकेशन डिटेल्स चिनोतु। अधुना टूलबार मध्ये फॉन्ट कलर पर्याये अधस्तनबाणं नुदतु, ततश्च अक्षरं हरितं कर्तुं हरितपिटकं नुदतु। अतः भवान् पश्यति यत् शीर्षकम् अधुना हरितवर्णीयम्। फॉन्ट साइज पर्यायस्य पार्श्वे भवान् बोल्ड, इटालिक, अंडरलाइन इति पर्यायत्रयं द्रक्ष्यति। यथा नाम सूचयति, इमानि त्वदीयलेख्यं बोल्ड, इटालिक अथवा अंडरलाइन करिष्यन्ति। अतः प्रथमं एजुकेशन डिटेल्स शीर्षकं चिनोतु। अधुना अक्षरं बोल्ड कर्तुं बोल्ड चित्रकं नुदतु। भवान् पश्यति यत् चितमक्षरं बोल्ड भवति। तथैव भवान् इटालिक चित्रकं नुदति चेत् तत् इटालिक मध्ये परिवर्तयति। अंडरलाइन इत्यत्र नुदतु। अंडरलाइन इत्यत्र नोदनेन अक्षरम् अधोरेखितं भवेत्। भवान् पश्यति यत् चितम् अक्षरम् अधुना अधोरेखितम्। शीर्षकं बोल्ड तथा च अंडरलाइन स्थापयितुं पुनः तमेव इटालिक पर्यायं नुदित्वा तम् अपनयतु। अन्य पर्यायद्वयं चितं भवतु च। अतः शीर्षकम् अधुना स्थूलम् अधोरेखितं चापि अस्ति। अत्र लिब्रियोफिस राइटर विषयकं स्पोकेन ट्यूटोरियल समाप्यते। अस्माभिः पठितं संक्षेपेण राइटर मध्ये अक्षरसंरेखनं,
चिह्नाङ्कनं क्रमाङ्कनं च राइटर मध्ये कट कॉपी पेस्ट आदि पर्यायाः बोल्ड अंडरलाइन इटालिक्स पर्यायाः राइटर मध्ये फॉन्ट नाम फॉन्ट आकारः फॉन्ट वर्णः च व्यापिका परीक्षा चिह्नाङ्कनं क्रमाङ्कनं च करोतु स्टाइल चिनोतु कतिचन बिन्दून् च लिखतु किञ्चन अक्षरं चिनोतु तस्य फॉन्ट नाम फ्री सान्स इति फॉन्ट आकारं 16 च इति परिवर्तयतु अक्षरं इटालिक्स करोतु फॉन्ट रक्तवर्णीयं करोतु अधस्तनसंधाने उपलब्धं चलच्चित्रं पश्यतु इदं स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयति भवत्सविधे उत्तमं बैण्डविड्थ नास्ति चेत् भवान् अवारोप्य तद् द्रष्टुं शक्नोति वयं स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयामः ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः वयं प्रमाणपत्रमपि दद्मः कृपया अधिकज्ञानार्थं spoken-tutorial.org इत्यत्र संपर्कं करोतु स्पोकेन ट्यूटोरियल् इति टॉक टू अ टीचर प्रकल्पभागः यः नेशनल मिशन ओन एजुकेशन थ्रू आईसीटी एमएचआरडी भारतसर्वकारेण साहाय्यीभूतः अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते एतत् पाठाय घाग नन्दिन्या योगदानं कृतं संपर्कार्थं धन्यवादाः